चतुर्विंशं दशकं 24 प्रह्लादचरितम्। हिरण्याक्षे पौत्री प्रवरवपुषा देवभवता हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः। हिरण्यप्रारम्भः कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्तं मधुरिपो। विधातारं घोरं सखलु तपसि त्वा न चिरतः पुरः साक्षात् कुर्वन् सुरनरमृगाद्यैरनिधनं। वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदं परिक्षुन्दन्निन्द्रात् अहरत दिवं त्वामगणयन्। निहन्तुं त्वां भूयः तव पदमवाप्तस्य चरिपोः बहिर्दृष्टेरन्तर्ददितहृदये सूक्ष्मवपुषा। नदन्नुच्चैस्तत्रापि अखिलभुवनान्ते च मृगयन्। भियायातं मत्वा सखलु जितकाशीनिववृते। ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणेः अधिगत भवद्भक्तिमहिमा। स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्त्वद्भक्तानां वरद परमोदाहरणताम्। सुरारीणां हास्यं तव चरणदास्यं निजसुते स दृष्ट्वा दुष्टात्मा गुरुभिरशिशिक्षच्चिरममुम्। गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वं तव चरणभक्त्यैव ववृधे। अधीतेषु श्रेष्ठं किमिति परिपृष्ठे ततनये भवद्भक्तिं वर्याम् अभिगदति पर्याकुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविदन् वधोपायान्नस्मिन् व्यतनुत भवत्पादशरणे। सशूलैराविद्धः सुबहुमथितो दिग्गजगणैः महासर्पैर्दष्टोऽपि अनशनगह्राहारविधुतः। गिरीन्द्रावक्षिप्तोऽपि अहह परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनकः गुरूक्त्या तद्गेहे किल वरुण पाशैस्तमरुणत्। गुरोश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशिषत्। पिता शृण्वन् बाल प्रकरमखिलं त्वत्स्तुतिपरं रुषान्दः प्राहैनं कुलहतककस्ते बलमिति। बलं मे वैकुण्ठः तव च जगतां चापि सबलं स एव त्रैलोक्यं सकलमिति धीरोऽयमगदीत्। अरे क्वासौ क्वासौ सकलजगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालोदिति सुतः। अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्।
सदा सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द। श्रीगुरुवायूरप्पा शरणं। श्रीहरये नमः।